गजाननाय नमः ॐ गणाध्यक्षाय नमः ॐ विघ्नराजाय नमः ॐ विघ्नेश्वराय नमः ॐ द्वेमातुराय नमः ॐ द्विमुखाय नमः ॐ प्रमुखाय नमः ॐ सुमुखाय नमः ॐ कृतिने नमः ओ सुप्रदीप्ताय नमः ॐ सुखनितये नमः ॐ सुराध्यक्षाय नमः ॐ सुरारिनुय नमः ॐ महागणपते नमः ओ मान्याय नमः ओ महाकालाय नमः ओ, ओ महाबलाय नमः लम्बजटाराय नमः ॐ ह्रस्वग्रीवाय नमः ॐ प्रदमाय नमः ॐ प्रज्ञाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ विघ्नकात्येय नमः ॐ विघ्नहन्त्रेय नमः ॐ विश्वनेत्रे नमः ॐ विराट्पतये नमः ॐ श्रीपतये नमः ॐ वाक्पतये नमः ॐ शृङ्गारिण नमः ॐ अश्रितवस्तदाय नमः ॐ शिवप्रियाय नमः ॐ शकरिणे नमः ॐ शाश्वताय नमः ॐ बिल्वान्विताय नमः ॐ बालोदत्ताय नमः ॐ भक्तनिधये नमः ॐ भावगम्याय नमः ॐ भावात्मजयाय नमः ॐ अग्रगामिने नमः ॐ मन्त्रकृतै नमः ॐ ीकरप्रभाय नमः ॐ सर्वाय नमः ॐ सर्वोपास्याय नमः ॐ सर्वकात्रै नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धये नमः ॐ पञ्चहस्ताय नमः ॐ पार्वतीनन्दनाय नमः भवै नमः ॐ कुमारगुरवे नमः ॐ कुञ्जासुरभञ्जनाय नमः ॐ कान्तिमते नमः ॐ धृतिमते नमः ॐ कमिणै नमः ॐ कपिथार्दलप्रियाय नमः ॐ ब्रह्मचारिण नमः ॐ ब्रह्मरूपिण नमः ॐ महादराय नमः ॐ मदोत्कटाय नमः ॐ महावीराय नमः ॐ मन्त्रिणे नमः ॐ मङ्गळसुस्वराय नमः ॐ प्रमदाय नमः ॐ ज्यायसै नमः ॐ यक्षकिन्नरसेविताय नमः ॐ गङ्गासुटाय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनादाय नमः ॐ वटवै नमः ॐ परस्मै नमः ॐ ज्योतिष नमः ॐ अक्रान्तपञ्चमिप्रभवय नमः ॐ अभिष्टवरदाय नमः ॐ मङ्गलप्रदाय नमः व्यक्तरूपाय नमः ॐ पुराणपुरुषाय नमः ॐ पूष्टे नमः ॐ पुरो नमः ॐ अग्रगण्याय नमः ॐ अग्रपूज्याय नमः ॐ अपकृपराक्रमाय नमः ॐ सत्यधर्मिण महेशाय नमः ॐ विषदाङ्गाय नमः ॐ मणिकिङ्किणीमेकलाय नमः ॐ समस्तदेवतामूर्तय नमः ॐ सहिष्णवे नमः ॐ ब्रह्मविद्यानिदानभुवे नमः ॐ जिष्णवे नमः ॐ विष्णुप्रियाय नमः ॐ भक्तजीविताय नमः ॐ जीवतमन्मथाय नमः ॐ ऐश्वर्यकारणाय नमः ॐ सत्यतोस्थिताय नमः ॐ विश्वदृश्यै नमः ॐ विश्वरक्षविदानकृते नमः ॐ कल्याणगुरवे नमः ॐ उन्मत्तवेषाय नमः ॐ परजयिनै नमः ॐ समस्तजगदादाराय नमः ॐ सर्वैश्वर्यप्रदाय नमः ॐ विनायकाय नमः इति श्रीविनायकाष्टोत्तरशतनामावलि सम्पूर्णम्